अथ त्रयोदशोऽध्यायः। भीमामरजासङ्गमनिवासः। नामधारक उवाच। आसाद्य भगवान् भीमां ततः किमकरोत् प्रभुः। श्रद्दधानाय मेषं स दुर्ग्रहं तस्य चेष्टितम्। सिद्ध उवाच। गान्धर्वनगरे भीमामरजासङ्गमे शुभे कृष्णापञ्चनदीयोगतुल्ये तस्थौ जगद्गुरुः। स्थित्वात्र गुप्तभावेन तत्रत्यब्राह्मणालयं गत्वा भिक्षां ययाचेसौ भक्तोद्धरणहेतवे। दीनभाविकसद्विप्रदत्तभिक्षाप्रियं द्विजाः श्रीविद्याढ्याः सन्ति स्म श्रीशं भक्तिप्रियं हरिं। यथार्के प्रसरत्यभ्रच्छन्नेऽपि द्योत इद्यथा सम्पुटस्थितकस्तूरीगन्धस्तद्वद्धरेर्गुणाः। एकदा दीनविप्रस्य गेहेच्युतरदाम्बशां महिषीं प्रेक्ष्य सप्राह ब्राह्मणीं देहि मे पयः। सा प्राहेयं वशा भारवाहिनी नासिका गुणा। योगक्षेममितोऽस्माकं जन्मतोऽपि लुलायवत्। मृषामावदतां दुग्ध्वा क्षीरं देहीति भाषिता। गुरुणापि वशां दुग्ध्वा काष्ठपात्रे लभत्पयः। विस्मिता सार्पयत्तस्मै कोष्णं कृत्वा पयो मुदा। पीत्वा क्षीरं ययौ प्रेम्णा श्रीगुरुः सङ्गमं द्रुतम्। तत एत्यगृहेशोदः श्रुत्वा सस्त्रीक एत्यतं। गुरुं सम्पूज्य लब्धेष्टवरो हृष्टोऽन्वगाद्गृहम्। अन्येद्युर्भारवाहार्थं वशामाहर्तुमागताः। कृषीवलाः प्रेक्ष्य दोहं शशंसुर्द्राङ्नृपायतत्। नृपोऽप्याकर्ण्य विप्रात्तच्चतुरङ्गबलान्वितः। गुर्वर्थं राजचिह्नानि गृहीत्वा सङ्गमं ययौ। तमेत्यप्रणिपत्योचे दण्डवद्गद्गदाक्षरः। पुलकाङ्कितदेहोराड् दीनं मां पाहि किङ्करम्। श्रीगुरुरुवाच। दण्डीवनचरोऽस्म्यङ्गभिक्षुस्त्वं सेनया सह। राजन् कस्मादिहानन्दसंरम्भादागतोऽसि किम्। राजोवाच। भवान् मायानरो भिक्षुर्नैवास्ति परमेश्वर। हित्वारण्यविहारम्भो पावनं कुरु मे पुरम्। इत्थं श्रुत्वा सकारुण्यमुदारं वाक्यमच्युतः। तथेत्युक्त्वा ययौ प्रेम्णा पुरं पावनपावनः। भेजे छत्रप्रकीर्णैराट्पादचारी सुखासने। उपवेश्य गुरुं विप्रवाहिते तूर्यनिस्वनैः। वेदघोषं द्विजाश्चक्रुर्मागधास्तोत्रमुत्तमं। जयघोषं तथाप्यन्य एवं गोपुरमागतः। गुरुः प्रत्यक्पथं पुर्या एत्याश्वत्थे भयङ्करं। सब्रह्मराक्षसं शक्रं
ददर्शातीन्द्रियः प्रभुः तद्दर्शनान्नराद्भूत्वा प्रशान्तो ह्यवरुह्य सः गुरुं नत्वोद्धरहरे कुयो नेर्मेत्युवाच तम् करस्तन्मूर्ध्नि विन्यस्तो गुरुनाथाभवन्नृवत् तमाह सङ्गमस्नानाच्छीघ्रं मुक्तो भविष्यसि इति श्रुत्वा नमस्कृत्य गुरुं स्नात्वा ससङ्गमे विहाय भौतिकं कायं मुमुचे कर्मबन्धनात् दृष्ट्वेदम्राडभिष्टूय तस्मा आम्रेडितोक्तिभिः पुरं नीत्वा सुमठिकां निर्मायास्मा उपानयत् खेदं विनयते स्मेष पूजारार्तिकगायनैः घोरं सांसारिकं प्रेम्णा नित्यं तदनुगो नृपः आह्निकं सङ्गमे भिक्षां ग्रामे निवसतिं मठे सकृत्वा भक्तवात्सल्याद् राण्निघ्नो भगवानभूत् श्रुत्वा श्रमानर्हचेष्टामस्यामंस्ताल्पधीर्यतिः भ्रष्टोऽयं दाम्भिक इति तं त्रिविक्रमभारती तज्ज्ञात्वा शेषहृत्संस्थः सर्वसाक्षी जगत्प्रभुः भूपं प्राहाद्य गन्तव्यं निन्दकार्दनहेतवे मन्निन्दकोऽस्ति कुमसी ग्रामे भिक्षुस्त्रिविक्रमः इति श्रुत्वा नृपो हृष्टो गमनायोपचक्रमे सुपालकेतूपवेश्य नृपचिह्नैः परिष्कृतं श्रीगुरुं कुमसी ग्रामं निन्येराड् यत्र भारती नृसिंहध्याननिष्ठोऽपि स तदा योगिमायया सम्भूय चञ्चलमना आजह्रे स्तोतुमीश्वरम् सुप्रसन्ननृसिंहेश दयाब्धे भक्तभावना कस्मात्तेद्य न सामीप्यं ध्याने स्तोष्ये दयस्व भोः स्तुत्वैवं स नदीतीरे ध्यानाज्ज्ञात्वा स्थितं विभुं त्रस्तचित्तोऽभ्यगाद्द्रष्टुमचिन्त्याव्यक्तविग्रहम् त्रिविक्रमो जवेनैत्ययोगिमायावृतान्तरः उच्चावचान्यतीन् दृष्ट्वा भूरिशो मोहमापसः व्यालोकिपरितस्तेन सर्वे सन्न्यासिरूपिणः ज्यायांसोऽपि कनीयांसः प्रशान्त दण्डिनोमिताः आहेशो विस्मितं तं यं धिक्करोष्यस्मिदाम्भिकः भ्रष्टः स इन्मयोद्भाव्य मायामसि परीक्षितः नृसिंहचिन्तकोऽसि त्वं यतिधर्मसुशिक्षितः सन्न्यासी लोकविज्ञातः सन्न्यस्तं ब्रूहि किं त्वया न्यस्तसूत्रशिखो दण्डी रागद्वेषाकुलान्तरः वेषानुकारी सन्न्यासी धर्मज्ञो वा भवेदपि दम्भिलक्षणजिज्ञासुरागतोऽस्म्यद्य कृत्स्नशः त्वं नृसिंहप्रसादेन विद्वंस्तद्वक्तुमर्हसि। त्रिविक्रम उवाच प्रत्याहतमतिस्तेऽस्मि भगवन्नीशमायया नापि वक्तुं हृषीकेश शक्यः पाहि दयानिधे
प्रपन्नोऽस्मि क्षमस्वेशमन्तून्मे ध्यानपुण्यतः साक्षाद्दृष्टं हि ते धाम नृसिंहोऽसि दयस्व भोः इति स्तुवति तस्मिन् स भगवान् पूर्वरूपतः प्रादुरासीत्तथाप्यन्ये सैन्या मन्त्री नृपस्फुटं सैन्यमध्ये स्थितं भूपवीजितं च त्रिविक्रमः विश्वरूपं स्वनेत्रेण न शशाकापि वीक्षितुं तमाह दुर्निरीक्ष्यं मे रूपं दिव्यदृशापि ते दर्शितं ध्यानहृष्टेन धामाथो पश्य लौकिकम् ततः प्रशान्तसन्न्यासिरूपेणावस्थितं हरिं दृष्ट्वा प्रकृतिगः प्राह भगवन्तं त्रिविक्रमः कायेन मनसा वाचा केवलैरिन्द्रियैरपि असत्कृतोऽसि विश्वात्मन्मया त्वां क्षामयेद्यतत् धन्योऽस्म्यनुगृहीतोऽस्मि कृतकार्योऽस्मि दर्शनात् रूपं पुरार्जुनायेदं दर्शितं मेद्यतत् पुनः हरे विद्याप्रवाहे मां मज्जन्तं ज्ञाननौकया कृपामरुत्सङ्गतया स्वात्मरूपतटं नय तीर्त्वा विद्यानदीं ज्ञानप्लवेन परमं पदं द्राग्यास्यत्रैव तिष्ठेति तमुक्त्वा श्रीगुरुर्ययौ क्षणात् स सैन्यभूपेन साकमेत्यमठं प्रभुः कर्ममार्गं तथा नेशश्चिकीर्षुर्लोकसङ्ग्रहम् इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे भीमामरजासङ्गमनिवासो नाम त्रयोदशः अवधूतचिन्तन श्रीगुरुदेवदत्त।